सतया श्रद्धया युक्तः तस्याराधनमीहते लभते च ततः कामान् मयैव ವಿಹಿತಾನ್ ಹಿತಾನ್. ಅವನು ಶ್ರದ್ಧೆಯಿಂದ ತನ್ನ ಇಷ್ಟದೇವತೆಯನ್ನು ಆರಾಧಿಸುತ್ತಾನೆ. ಅವನಿಗೆ ಆ ದೇವತೆಯ ಮೂಲಕವೇ ಅವನ ಇಷ್ಟಾರ್ಥಗಳನ್ನು ಕೊಡುವವನು ನಾನೇ. Endowed with such faith, one worships that form and obtains his objects of desires, which in reality are ordained by me alone. सतया श्रद्धया युक्तः सतया श्रद्धया युक्तः सतया श्रद्धया युक्तः तस्याराधनमीहते तस्याराधनमीहते तस्याराधनमीहते. सतया श्रद्धया युक्तः तस्याराधनमीहते सतया श्रद्धया युक्तः तस्याराधनमीहते सतया श्रद्धया युक्तः तस्याराधनमीहते लभते च ततः कामान् लभते च ततः कामान् लभते च ततः कामान् मयैव विहितान् हितान् मयैव विहितान् हितान् मयैव विहितान् हितान् लभते च ततः कामान् मयैव विहितान् हितान् लभते च ततः कामान् मयैव विहितान् हितान् लभते च ततः कामान् मयैव विहितान् हितान्. सतया श्रद्धया युक्तः तस्याराधनमीहते लभते च ततः कामान् मयैव विहितान् हितान्. सतया श्रद्धया युक्तः तस्याराधनमीहते लभते च ततः कामान् मयैव विहितान् हितान्. सतया श्रद्धया युक्तः तस्याराधनमीहते लभते च ततः कामान् मयैव विहितान् हितान्. ಧನ್ಯವಾದ. ನಮಸ್ಕಾರ. ಶುಭವಾಗಲಿ.